अथ द्वितीयोऽध्यायः। व्यास उवाच इति सम्प्रश्नसंहृष्टो विप्राणाम् रौमहर्षणिः प्रतिपूज्य वचस्तेषाम् प्रवक्तुमुपचक्रमे। सूत उवाच यम् प्रव्रजन्तम् अनुपेतमपेतकृत्यम् द्वैपायनो विरहकातराजुहाव। पुत्रेति तन्मयतया तरवोऽभिनेदुः तम् सर्वभूतहृदयम् मुनिमानतोऽस्मि। यस्वानुभावम् अखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षताम् तमोन्धम् संसारिणाम् करुणयाः पुराणगुह्यम् तम् व्याससूनुमुपयामि गुरुम् मुनीनाम्। नारायणम् नमस्कृत्य नरम् चैव नरोत्तमम् देवीम् सरस्वतीम् व्यासम् ततो जयमुदीरयेत्। मुनयः साधु पृष्टोऽहम् भवद्भिर्लोकमङ्गलम् यत्कृतः कृष्णसम्प्रश्नो येनात्मा सुप्रसीदति। स वै पुंसाम् परो धर्मो यतो भक्तिरधोक्षजे अहैतुक्यप्रतिहता ययात्मा सम्प्रसीदति। वासुदेवे भगवति भक्तियोगः प्रयोजितः जनयत्याशु वैराग्यम् ज्ञानम् च यदहैतुकम्। धर्मस्वनुष्ठितः पुंसाम् विश्वक्सेन कथासु यः नोत्पादयेत् यदि रतिम् श्रम एव हि केवलम्। धर्मस्य ह्यापवर्गस्य नार्तोऽर्तायोपकल्पते नार्तस्य धर्मैकान्तस्य कामो लाभाय हि स्मृतः। कामस्य नेन्द्रियप्रीतिः लाभो जीवेत यावता जीवस्य तत्त्वजिज्ञासा नार्तो यश्चेह कर्मभिः। वदन्ति तत्तत्त्वविदः तत्त्वम् यज्ञानमद्वयम् ब्रह्मेति परमात्मेति भगवानिति शब्द्यते। तच्छ्रद्धधाना मुनयो ज्ञानवैराग्ययुक्तया पश्यन्त्यात्मनि चात्मानम् भक्त्या श्रुतगृहीतया। अतः पुंभिर्द्विजश्रेष्ठा वर्णाश्रमविभागशः स्वनुष्ठितस्य धर्मस्य संसिद्धिर्हरितोषणम्। तस्मादेकेन मनसा भगवान् सात्वताम् पतिः श्रोतव्यः कीर्तितव्यश्च ध्येयः पूज्यश्च नित्यदा। यदनुध्यासिना युक्ताः कर्मग्रन्थिनिबन्धनम् चिन्तन्ति कोविदास्तस्य को न कुर्यात् कथारतिम्। शुश्रूषो श्रद्दधानस्य वासुदेव कथारुचिः स्यान्महत्सेवया विप्राः पुण्यतीर्थनिषेवणात्। शृण्वताम् स्वकथाम् कृष्णः पुण्यश्रवणकीर्तनः हृद्यन्तस्तो ह्यभद्राणि विधुनोति सुहृत्सताम्। नष्टप्रायेषु अभद्रेषु नित्यम् भागवतसेवया भगवत्युत्तमश्लोके भक्तिर्भवति नैष्टिकी। तदा रजस्तमो भावाः कामलोभादयश्च ये चेतयेतैरनाविद्धम् स्थितम् सत्त्वे प्रसीदति। एवम् प्रसन्नमनसो भगवद्भक्तियोगतः भगवत्तत्त्वविज्ञानम् मुक्तसङ्गस्य जायते। विद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि दृष्ट एवात्मनीश्वरे। अतो वै कवयो नित्यम् भक्तिम् परमया मुदा वासुदेवे भगवती कुर्वन्ति आत्मप्रसादनीम्। सत्त्वम् रजस्तम इति प्रकृतेर्गुणास्तैः युक्तः परः पुरुष एक इहास्य धत्ते। स्थित्यादये हरिविरिञ्चि हरेति संज्ञाः
श्रेयांसि तत्र खलु सत्त्वतनोर्नृणां स्युः पार्थिवाद्दारुणो धूमः तस्मादग्निस्त्रयीमयः तमसस्तु रजस्तस्मात् सत्त्वं यद्ब्रह्मदर्शनम् भेजिरे मुनयोथाग्रे भगवन्तम् अधोक्षजम् सत्त्वं विशुद्धं क्षेमाय कल्पन्ते येनुतानिह मुमुक्षवो घोररूपान् हित्वा भूतपतीनत नारायणकलाः शान्ताः भजन्ति ह्यनसूयवः रजस्तमः प्रकृतयः समशीला भजन्ति वै पितृभूतप्रजेशालीन् श्रियैश्वर्यप्रजेप्सवः वासुदेवपरा वेदा वासुदेवपरामखाः वासुदेवपरा योगा वासुदेवपरा क्रियाः वासुदेवपरं ज्ञानम् वासुदेवपरं तपः वासुदेवपरो धर्मो वासुदेवपरा गतिः स एवेदं ससर्जाग्रे भगवानात्ममायया सदसद्रूपया चासौ गुणमय्या गुणो विभुः तया विलसितेष्वेषु गुणेषु गुणवानिव अन्तः प्रविष्टा भाति विज्ञानेन विजृम्भितः यथा ह्यवहितो वह्निः दारुष्वेकस्वयोनिषु नानेव भाति विश्वात्मा भूतेषु च तथा पुमान् असौ गुणमयैर्भावैः भूतसूक्ष्मेन्द्रियात्मभिः स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भूतेषु तद्गुणान् भावयत्येष सत्त्वेन लोकान् वै लोकभावनः लीलावतारानुरतो देवतिर्यङ्नरादिषु इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे द्वितीयोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।